श्री गुरुभ्यो नमः। परिभाषेन्दु शेखर ग्रंथे अर्थवद्ग्रहणे न अनर्थकस्य इति परिभाषा किंचिदिव पठिता। तत्र विशिष्टरूप उपादाने उपस्थितार्थस्य त्यागे उपस्थितार्थस्य शब्दं प्रति विशेषणतया अन्वयसंभवे त्यागे मानाभावः अस्याः मूलम् इति पर्यन्तं पाठितम्। अर्थवद्ग्रहणे नानर्थकस्य इति परिभाषा स्वीकारे किं बीजम् इति पृष्टे एतदेव बीजम् इति किञ्चित् प्रदर्शितं। किम् इत्युक्ते ह्यः एव प्रतिपादितवान्, सूत्रेषु कोऽपि शब्दः विद्यते, लोके शब्दः यदा प्रयुज्यते तदानीं तादृशशब्दापेक्षया अन्यः कश्चन अर्थत्वेन स्वीक्रियते। घटः इति एकः शब्दः प्रयुज्यते, तस्य अर्थत्वेन वाच्यत्वेन कम्बुग्रीवादिमान् कश्चन अन्यः अर्थवाच्यत्वेन स्वीक्रियते। एवमस्ति लोकव्यवहारः। शास्त्रे तावत् यदा शब्दः उच्चार्यते तदानीं तादृश आनुपूर्वी विशिष्टः स एव शब्दः वाच्यत्वेन ग्राह्यः इति निर्णीतं बहुत्र। स्वं रूपं शब्दस्य शब्दसंज्ञा इत्यादिषु अस्माकं सिद्धान्ताः दृश्यन्ते। तदानीं यदा सूत्रे कश्चन शब्दः उच्चार्यते तदानीं सार्थकः कश्चन शब्दः अपि उपस्थितः, निरर्थकः कश्चन शब्दः उपस्थितः। उभयोर्मध्ये कतरः ग्राह्यः इति प्रश्नः। तदानीं सार्थकः एव शब्दः ग्राह्यः इति अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषायाः तात्पर्यम्। किम् एवम् अङ्गीकारे किं बीजं किं कारणम् इत्युक्ते तदेव ह्यः उक्तवान्। इदानीं सूत्रे एकः शब्दः प्रयुज्यते, तस्य वाच्यत्वेन अन्यः कश्चन शब्दः वाच्यत्वेन स्वीक्रियते, तस्य विशेषणत्वेन तस्य अर्थः उपस्थितः। एवञ्च एकस्य शब्दस्य विशेषणत्वेन अर्थः उपस्थितः। अन्यः यः निरर्थकः शब्दः तस्य विशेषणत्वेन कोऽपि अर्थः न उपस्थितः। एवञ्च एवम् उभावपि शब्दौ उपस्थितौ, अनर्थकशब्दः सार्थकशब्दः। तत्र उभयोर्मध्ये यः सार्थकः शब्दः सः यदि त्यज्यते इत्युक्ते निरर्थकः अपि शब्दः ग्राह्यः इति यदि सिद्धान्तं वयं स्वीकुर्मः तर्हि सार्थकशब्दविषये एकः अर्थः उपस्थितः किल, तस्य अर्थस्य त्यागः कर्तव्यः। तस्य अर्थस्य त्यागे किमपि प्रमाणं नास्ति इति कृत्वा अर्थेन सहितः सः शब्दः ग्राह्यः। एवञ्च अर्थवान् शब्दः एव सूत्रे श्रूयमानशब्दस्य वाच्यत्वेन ग्राह्यः, तदेव बीजम् इति वदति। ह्यः उक्तं विशिष्टरूप उपादाने इति। विशिष्टरूप उपादानं नाम सूत्रे वार्तिके तत्र ह्यः पाठितं प्रात् ऊढ प्रादुहोढोढ्येष इष्येषु इति। तत्र ऊढ इति शब्दः पठितः, तदेव विशिष्टं रूपम्, आनुपूर्वी विशिष्टं किञ्चित् रूपं, शब्दस्वरूपं रूपम् इत्युच्यते। विशिष्टरूप उपादाने सति तर्हि ऊढ इति शब्दः यदा उच्चार्यते उपादीयते तदानीम् उपस्थितस्य अर्थस्य तस्य अर्थोपि उपस्थितः भवति। उपस्थितः अर्थः शब्दं प्रति विशेषणं भवति। इदानीम् अस्माकं व्यवहारानुरोधेन तत्र शब्दः अपि अस्ति, अर्थः अपि अस्ति। अस्माकं व्यवहारानुरोधेन कुत्रचित् शब्दं प्रति अर्थः विशेषणं भवति, कुत्रचित् अर्थं प्रति शब्दः विशेषणं भवति। यस्मिन् लोकव्यवहारे अर्थः प्रधानः इति कृत्वा तत्र शब्दः विशेषणं भवति। व्याकरणशास्त्रे तावत् शब्दः प्रधानः इति कृत्वा तत्र अर्थः विशेषणं भवति इति भेदः। एवञ्च विशिष्टरूप उपादाने सति उपस्थितार्थस्य शब्दं प्रति विशेषणतया उपस्थितः अर्थः शब्दं प्रति विशेषणं भवति। अन्वयसंभवे विशेषणत्वेन तस्य अन्वयः सम्भवत्येव। प्रधानतया अन्वयः मास्तु। किं कारणम् इत्युक्ते शब्दशास्त्रे शब्दस्य एव प्राधान्यं।
शब्दस्य एव प्राधान्यम् इत्युक्ते शब्दः एव ग्राह्यः इति न, अर्थोपि विशेषणत्वेन तत्र यदि उपतिष्ठति तर्हि कोऽपि दोषः नास्ति इति तात्पर्यम्। अन्वयसम्भवे त्यागे मानाभावः अस्याः मूलम्। तदनन्तरम् अत्र अर्थः कल्पितान्वयव्यतिरेककल्पितः शास्त्रीयोऽपि गृह्यते इति संख्यायाः इति सूत्रे भाष्ये स्पष्टम्। अयमपि विषयः किञ्चिदिव स्पृष्टः। अत्र अर्थः इत्युक्ते शब्दस्य वाच्यार्थः। वाच्यार्थः तावत् अस्माकं दृष्ट्या द्विविधः विद्यते। लोकप्रसिद्धः कश्चन वाच्यार्थः, व्याकरणशास्त्रमात्रप्रसिद्धः कश्चन वाच्यार्थः इति। कथम् इत्युक्ते इदानीं घटमानय इति शब्दः अस्ति, इति वाक्यमस्ति। तत्र घटम् इति शब्दः लोके प्रयुज्यते। सर्वोऽपि लोकः घटम् इति शब्दं जानाति। घटशब्दस्य तत्र कर्मीभूतघटः अथवा घटरूपकर्मकारकम् इति लोकः जानाति। परन्तु तत्र घट इति एकः भागः प्रकृतिः अस्ति, अम् इति एकः भागः प्रत्ययः अस्ति इति लोकः न जानाति। शब्दविवेकमपि नास्ति, शब्दविवेकोऽपि नास्ति, अर्थज्ञानमपि नास्ति। घटशब्दस्य एव कम्बुग्रीवादिमान् अर्थः, अम् इति प्रत्ययस्य तावत् कर्म अर्थः अथवा कर्मत्वम् अर्थः इति एतत् सर्वं लोकः न जानाति। अतः लोके इदानीं लोकरीत्या तावत् घटम् इत्येव सार्थकम्, अम् इति शब्दः एव नास्ति। अतः अम् इति अयं सार्थकः एव न। यतः तादृशशब्दः अप्रसिद्धः, अतः तस्य अर्थोऽपि अप्रसिद्धः। एवञ्च अत्र इदानीं किमुक्तं, यदा शब्दः स्वीक्रियते अर्थविशिष्टशब्दः स्वीक्रियते इति उक्तं। तत्र अर्थः नाम लोकप्रसिद्धः अर्थः वा उत व्याकरणशास्त्रैकप्रसिद्धः। व्याकरणशास्त्रप्रसिद्धः इत्युक्ते वैयाकरणाः जानन्ति अम् इति एकः प्रत्ययः अस्ति, अम् औट् शस् इत्यत्र पठितः विहितः, अम् इत्यस्य कर्मकारकम् इत्यर्थः इति वैयाकरणाः। एवञ्च वैयाकरणैः अम् इत्यस्य कर्म इत्यर्थः, कर्मकारके तावत् अम् इत्यस्य शक्तिः विद्यते इति वैयाकरणानां यः व्यवहारः सः कल्पितः इत्युक्ते लोके अविद्यमानः व्याकरणशास्त्रव्यवहारार्थम् आचार्येण कल्पितः। एवञ्च तत्र अन्वयव्यतिरेकौ अपि कल्पितौ। अन्वयव्यतिरेकौ कथं कल्पितौ इत्युक्ते यत्र यत्र अम् इति प्रत्ययः तत्र कर्मत्वप्रतीतिः अथवा कर्मप्रतीतिः, यत्र यत्र कर्मप्रतीतिः अपेक्ष्यते तत्र अम् इत्यादि प्रत्ययानां प्रयोगः। इत्येवं रीत्या यत्र तावत् अम् इति प्रयोगाभावः तत्र सर्वत्र कर्मप्रतीत्यभावः प्रायः। इत्येवं रीत्या कथञ्चित् अन्वयव्यतिरेक व्याप्तिः स्वीक्रियते। अन्वयव्याप्तिः व्यतिरेकव्याप्तिः इति एतद् उभयमपि कल्प्यते इत्युक्ते लोके नास्ति। अतः कल्पिताभ्याम् अन्वयव्यतिरेकाभ्यां प्रत्ययादीनां यः अर्थः कल्प्यते सोऽपि अर्थः तम् अर्थम् आदाय अपि कश्चन शब्दः अर्थवान् इति वक्तुं शक्यते। एवञ्च सूत्रेषु यदि कोऽपि प्रत्ययः निर्दिश्यते इदानीं तर्हि सः प्रत्ययः सार्थकः एव प्रत्ययः ग्राह्यः। सार्थकः इत्युक्ते व्याकरणशास्त्रे प्रसिद्धः यः अर्थः तादृश अर्थविशिष्टः एव प्रत्ययः स्वीकर्तव्यः। इदानीं तव्यतव्यानि यरः इति पठति, तत्र तावत् तव्य इति विद्यते। अयं तावत् तव्य इति सार्थकः शास्त्ररीत्या, तत्र सार्थकः शास्त्रे तव्यप्रत्ययस्य यः अर्थः कल्पितः तादृश अर्थविशिष्टः तव्यप्रत्ययः ग्राह्यः। अन्यत्र लोके कुत्रापि तव्य इति श्रूयते, अनर्थकः शब्दः तव्य इति श्रूयते, सः न ग्राह्यः। एवं रीत्या अस्य अर्थः। अत्र अर्थः कल्पितान्वयव्यतिरेककल्पितः शास्त्रीयोऽपि गृह्यते। एतत् कुत्र विद्यते इत्युक्ते संख्यायाः इति सूत्रे भाष्ये स्पष्टं भवतु। अन्यः विषयः इयं वर्णेषु न इति लस्य इत्यत्र भाष्ये स्पष्टम्। इयं वर्णग्रहणेषु न, वर्णग्रहणं केवलं वर्णः कश्चन गृह्यते, तत्रापि इदानीम् अस्य च्वौ इति विद्यते, तत्र अ इति शब्दः गृहीतः। अ इति शब्दस्य कः वाच्यः? अ इति शब्दः एव वाच्यः। तत्र पश्यतु, अनर्थकः अ इति वर्णः विद्यते, सार्थकः तत्र विष्णुवाचकः अ इति शब्दः अपि अस्ति। तर्हि अस्य च्वौ इत्यत्र
किं विष्णुवाचकः एव आ इति शब्दः ग्राह्यः वा आ इति वर्णः ग्राह्यः वा उत अनर्थकः ग्राह्यः वा इति संशयः। एवं रीत्या सर्वत्र केवलवर्णग्रहणं यत्र यत्र विद्यते तत्र सर्वत्र एवमेव। एरच् इति विद्यते, येः इति विद्यते, तर्हि तत्र इकारात् इति विद्यते। स च इकारः सार्थकः एव यदि ग्राह्यः तर्हि मन्मथवाचकः इ इति कश्चन विद्यते। अस्य अपत्यम् इहि इति, विष्णोः अपत्यं पुमान् तावत् मन्मथः इति कृत्वा तस्य इहि इति नाम। एवञ्च तादृशमन्मथार्थकः यः इ इति विद्यते, तस्मात् यदि तादृशः कश्चन धातुः स्यात् तर्हि तस्मादेव अच् प्रत्ययः इत्येवं रीत्या तत्र अनिष्ट अर्थापत्तिः स्यात्। अतः किं वदति, वर्णग्रहणेषु इयं परिभाषा नास्ति इत्युक्ते अर्थवान् एव वर्णः वाच्यत्वेन ग्राह्यः इति न। इयं वर्णग्रहणेषु न इति लस्य इत्यत्र भाष्ये स्पष्टम्। अत एव एषा विशिष्टरूप उपादानविषया इति वृद्धा। पूर्वमेव उक्तम्। अर्थवत् इत्युक्ते अर्थवान् शब्दः। अर्थवान् कः शब्दः? विशिष्टरूपयुक्तः अर्थवान् शब्दः इत्युक्ते अनुपूर्वी विशिष्टः। अनुपूर्वी विशिष्टः इत्युक्ते वर्णरूपः, केवलं वर्णः अनुपूर्वी विशिष्टः न भवति। वर्णः इत्युक्ते एकाकी एव वर्णः। अत एव वर्णविषये इयं परिभाषा न प्रवर्तते इति मनसि कृत्वा एव अस्याः परिभाषायाः विषयः कः इति वृद्धाः कथं निर्दिष्टवन्तः इति पृष्टे विशिष्टरूप उपादानविषया। यत्र सूत्रे रूपम् इत्युक्ते शब्दस्वरूपं, शब्दः तत्र विशिष्टरूपवत्वेन इत्युक्ते अनुपूर्वी विशिष्टत्वेन उपात्तः, तत्र एव इयं परिभाषा इति वृद्धाः वदन्ति। एतन्मूलकमेव येन विधिः इत्यत्र भाष्ये पठ्यते, अलैव अनर्थकेन तदन्तविधिः इति। तदपि तत्र पश्यतु, अनर्थकेन अला तदन्तविधिः। यः अल् इत्युक्ते वर्णपर्यायः, अल् इत्युक्ते वर्णग्रहणं। तत्र यः वर्णः अनर्थकः विद्यते तत्र एव तदन्तविधिः इति। इदानीम् एरच् इत्येव स्वीकरोतु। येः इति विद्यते, इकारात् इत्यर्थः, धातोः इति अनुवर्तते, तर्हि विशेषणं भवति। तेन येन विधिस्तदन्तस्य इति सूत्रेण इ इत्यस्य कः अर्थः? इकारान्तात् धातोः अच् प्रत्ययः इति अर्थः। एवं रीत्या सर्वत्र अस्य इति विद्यते अकारान्तस्य इति अर्थः, अस्य चो इत्यादिषु। एवञ्च तदन्तविधिः कदा भवति इत्युक्ते, सर्वत्र यद्यद् विशेषणं विद्यते सर्वस्यापि विशेषणस्य विषये तदन्तविधिः इति न। यत् विशेषणं वर्णरूपं विद्यते, केवलवर्णरूपं विद्यते, अनुपूर्वी विशिष्टं नास्ति। पुनः वदामि, यत् विशेषणं सूत्रे केवलवर्णरूपं विद्यते, अनुपूर्वी विशिष्टं नास्ति, तत्र एव येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधिः कर्तव्यः। तेन किं भवति? इकारात् केवलं वर्णग्रहणम्, अतः वर्णग्रहणे अर्थवग्रहणपरिभाषा नास्ति। एवञ्च इकारात् इत्यस्य इकारान्तात् इत्यर्थः, अस्य इत्युक्ते अकारान्तस्य इत्यर्थः। यत्र तावत् विशिष्टरूपम् उपादीयते तत्र येन विधिः तदन्तस्य इति न भवति। तत्र येन विधिः इति सूत्रेण तदन्तविधिः न भवति, यत्र तावत् आनुपूर्वविशिष्टम् उपादानं विद्यते। अतः एतन्मूलकमेव येन विधिः इति भाष्ये पठ्यते, अलैवानर्थकेन तदन्तविधिः इति। तदनन्तरं किञ्च स्वरूपम् इति शास्त्रे स्वशब्देन आत्मीयवाचिना अर्थः गृह्यते, रूपशब्देन स्वरूपम्, एवञ्च तदुभयं शब्दस्य संज्ञी इति तदर्थः। तत्र अर्थः न विशेष्यः, तत्र शास्त्रीयकार्य असम्भवात्, किन्तु शब्दविशेषणम्। एवञ्च अर्थविशिष्टः शब्दः संज्ञी इति फलितं, तेन एषा परिभाषा सिद्धा इति भाष्ये स्पष्टम्। इदानीं किं वक्तव्यम्? इयं परिभाषा केन प्रकारेण व्याकरणशास्त्रे सिद्धा भवति? सर्वत्र अस्माभिः विचार्यते, किं लोकन्यायमाधारीकृत्य काचन परिभाषा पाणिनिव्याकरणे अङ्गीक्रियते, उत ज्ञापकं किमपि आश्रित्य, अथवा परिभाषया यः अर्थः स्पष्टतया उच्यते सः अर्थः केनापि सूत्रेण ज्ञापितः एव,
तत्र प्रकारान्तरेण सः अर्थः प्राप्यते एव, प्राप्नोति एव, प्राप्तस्य एव अर्थस्य इयं परिभाषा स्पष्टतया प्रतिपादनं करोति इति एवं वा अस्माभिः स्पष्टीकर्तव्यं। तद्वदति स्वं रूपं शब्दस्य इति सूत्रपर्यालोचनया एव अस्याः परिभाषायाः अर्थः सिद्ध्यति। एवञ्च अनया परिभाषया यः अर्थः प्रतिपाद्यते सः सूत्रतः एव प्रतिपाद्यते, परन्तु सूत्रे तावत् अस्पष्टं विद्यते, इदं वचनं तावत् स्पष्टं विद्यते इति भेदः। कथम् इत्युक्ते वदति, स्वं रूपं शब्दस्य इति विद्यते किल, अशब्दसंज्ञा इति अन्यः विषयः, तं त्यजामः। शब्दस्य स्वं रूपम् इति अस्ति। शब्दस्य इत्युक्ते पाणिनिसूत्रेषु यदि कोऽपि शब्दः उच्चार्यते तर्हि तस्य शब्दस्य कः वाच्यः इति प्रश्ने स्वं रूपम् इति द्वौ वाच्यौ। स्वं नाम किम् इत्युक्ते यः शब्दः सूत्रे उपात्तः स एव शब्दः तस्य वाच्यः अपि भवति। लोकापेक्षया अत्र अयमेव व्यवहारः भिन्नः। लोके तावत् यदि शब्दः प्रयुज्यते तर्हि वाचकात् भिन्नः एव वाच्यः भवति। वाच्यकोटौ वाचकस्य न अन्तर्भावः लोके। घटः इति वाचकः, कम्बुग्रीवादिमान् वाच्यः, वाच्यकोटौ तावत् घटः इति शब्दस्य न अन्तर्भावः। एवं लोके व्याकरणशास्त्रे तावत् शब्दस्य सूत्रेषु प्रयुक्तस्य शब्दस्य रूपम् इत्युक्ते स्वरूपम् इत्युक्ते स एव शब्दः। अग्नेर्ढक् इत्युक्ते अग्नेः इत्यत्र अग्नि इति शब्दः तत्र उपात्तः सूत्रे। एवञ्च तस्य शब्दस्य कः अर्थः इत्युक्ते इति पृष्टे ज्वालादिविशिष्टः पदार्थः सः न, अपि तु अकार गकार नकार इकार रूप आनुपूर्वी विशिष्टं रूपं स्वरूपमेव तस्य शब्दस्य वाच्यः। एवञ्च वह्निः अग्नि इति वाचकः, वह्निः इति वाच्यः। स्वं शब्दस्य कः अर्थः इत्युक्ते स्वकीयः, आत्मीयः, स्वशब्दस्य आत्मीयः। शब्दस्य आत्मीयः कः इति आलोच्यमाने शब्दस्य अर्थः एव आत्मीयः। यतः वागर्थाविव सम्पृक्तौ इति उक्तवत्, यत्र शब्देन साकमेव अर्थः अस्ति इति कारणात् आत्मीयशब्देन अर्थः गृह्यते। तर्हि इदानीं पुनः पश्यन्तु, शब्दस्य कः वाच्यः इति प्रश्नः। शब्दस्य स्वम् इत्युक्ते स्वकीयः अर्थः अपि वाच्यः भवति, स्वं शब्दस्य आनुपूर्वी अपि वाच्या भवति। तर्हि द्वौ वाच्यौ। तर्हि अग्निशब्दस्य तत्र ज्वालादिविशिष्टवह्निपदार्थः अपि वाच्यः, तदनन्तरं तावत् अग्नि इति शब्दः अपि वाच्यः इति प्रथमं फलति। तदनन्तरं किं भवति, उभयोर्मध्ये किं वा विशेषणं भवति, किं वा विशेष्यं भवति इति प्रश्ने शब्दशास्त्रम् इति कारणात् शब्दः विशेष्यं भवति, अर्थः तावत् विशेष्यं भवति। तर्हि शब्दस्य वाच्यं यत् रूपम् इत्युक्ते स्वरूपं तत् विशेषणं भवति। स्वम् इत्युक्ते स्वकीयः अर्थः विशेषणं भवति, शब्दः विशेष्यं भवति। एवं रीत्या अर्थः कस्य स्वं रूपं शब्दस्य इत्युक्ते किं फलति, यत्र आचार्येण कश्चन शब्दः सूत्रे उच्चार्यते तर्हि तस्य शब्दस्य वाच्यत्वेन स एव शब्दः ग्राह्यः, स च अर्थविशिष्टः स्यात्। इत्युक्ते स्वम् इत्युक्तत्वात् स्वविशिष्टं रूपं, स्वनाम अर्थः, अर्थविशिष्टं रूपम् इत्युक्ते शब्दः स्यात् इति उक्तत्वात् अनया परिभाषया यत् फलति तत् स्वं रूपं शब्दस्य इति सूत्रादेव फलति। एवञ्च सूत्रतः एव इयं परिभाषा सिद्धा इति वदति नागेशः। किञ्च स्वं रूपम् इति सूत्रे स्वशब्देन, स्वशब्दस्य कः अर्थः, आत्मीयवाचिना, स्वशब्दः आत्मीयवाची। एवञ्च तेन स्वशब्देन कः गृह्यते, अर्थः गृह्यते। एवम् एकः विषयः। रूपशब्देन स्वरूपम्, एवञ्च तदुभयं शब्दस्य संज्ञी इति तदर्थः, स्वरूपं शब्दस्य अर्थः। तदनन्तरं तत्र अर्थः न विशेष्यः, तत्र शास्त्रीयकार्य असम्भवात्। तत्र उभावपि प्रथमं समानावेव,
परन्तु उभयोर्मध्ये अर्थं लोकव्यवहारः अर्थप्रधानः। किं कारणम् इत्युक्ते अर्थम् आधारीकृत्य एव लोकव्यवहारः चलति, परन्तु शास्त्रव्यवहारः अर्थप्रधानः नास्ति। किं कारणम्? अर्थम् आधारीकृत्य व्यवहारः शास्त्रे न चलति। एवञ्च अर्थे शास्त्रीयकार्य असम्भवात् अर्थः विशेष्यं न भवति, विशेष्यः न भवति, अपि तु विशेषणं भवति। शास्त्रीयकार्य असम्भवात् किन्तु शब्दविशेषणम्। एवञ्च किं फलितम्? अर्थविशिष्टः शब्दः संज्ञी। संज्ञा तावत् सूत्रे श्रूयमानः शब्दः संज्ञा। तस्य संज्ञी वाच्यः कः इत्युक्ते अर्थविशिष्टः शब्दः इति फलति। तेन एषा परिभाषा सिद्धा इति भाष्ये स्पष्टम् इति 14 परिभाषा समाप्ता भवति। इतः परं तावत् 15 परिभाषा। इदानीम् अन्या काचन समस्या भवतु। इदानीं सूत्र उपात्तस्य शब्दः एव वाच्यः, स च शब्दः अर्थविशिष्टः इति उक्तं किल। अर्थरहितः न ग्राह्यः, अर्थविशिष्टः ग्राह्यः। अर्थोऽपि द्विविधः विद्यते। गौणः अर्थः, मुख्यः अर्थः। एवञ्च इदानीं शब्दः अर्थविशिष्टः शब्दः एव द्विविधः जातः। अर्थवान् शब्दः द्विविधः। गौणार्थविशिष्टः एकः शब्दः, मुख्यार्थविशिष्टः एकः शब्दः इति उभौ शब्दौ प्राप्तौ। इतः पूर्वं तावत् सार्थकशब्दः निरर्थकशब्दः इति उभौ प्राप्तौ। तयोर्मध्ये सार्थकः ग्राह्यः इति सिद्धान्तः भवतु। इदानीं सार्थकशब्दः एव द्वेधा भिन्नः। गौणार्थकशब्दः, मुख्यार्थकशब्दः, उभयोर्मध्ये कः ग्राह्यः इति इदानीं विचारः। तत्र अवतारिका एवम् अस्ति, ननु एवमपि महद्भूतश्चन्द्रमाः इत्यत्र आन्महतः समानाधिकरणजातीययोः इति आत्वापत्तिः अत आह। तत्र महादेवः इति शब्दः विद्यते। तत्र कथं, तत्र महत् शब्दः एव किल, तत्र महा इति कथं श्रूयते इत्युक्ते आन्महतः समानाधिकरणजातीययोः इति अस्ति। तत्र यदा तावत् समानाधिकरण्यं विद्यते तदानीं महत् इत्यस्य आत्वं भवति। इदानीं महांश्चासु देवश्च इति महान् कः? शिवः महान्। देवः कः? शिवः एव देवः। एवञ्च उभयोः समानाधिकरण्यं विद्यते। आन्महतः समानाधिकरणजातीययोः। तत्र महान् इति शब्दः मुख्यः। किं कारणम् इत्युक्ते वस्तुतः शिवः महान् एव। अतः सूत्रे कथम् आन्महतः इति सूत्रे महत् इति शब्दः विद्यते। महत् इति शब्दस्य महत् शब्दः एव अर्थः वाच्यः। स च महत् शब्दः कथं स्यात् इत्युक्ते सार्थकः स्यात्। एवञ्च महत्त्वविशिष्टशिववाचकः महत् शब्दः सार्थकः इति कारणात् तत्र आत्वं कुर्मः। तेन किं भवति? महादेवः, महाविष्णुः इत्यादि शब्दाः निष्पद्यन्ते। भवतु। इदानीं चन्द्रः अस्ति, सः वस्तुतः महान् न, सः अतीव स्वल्पः एव अस्ति। परन्तु शिवस्य शिरसि सः स्थितः। एवञ्च वस्तुतः यद्यपि महान्, तथापि महान्तम् आश्रित्य शिरसि तिष्ठति इति कारणात् सः महान् इति उपचारेण उच्यते। एकः प्रयोगः। वस्तुतः महान् नास्ति, परन्तु महतां संसर्गेण अयं तावत् महत्तुल्यः जातः इति। तादृशप्रयोगे महद्भूतः चन्द्रमाः यद्यपि महान् न, तथापि इदानीं महान् इव भूतः महद्भूतः इति प्रयोगः। तत्र कश्चन पृच्छति, इदानीं पश्यतु महद्भूतः कः? चन्द्रमाः। तर्हि अत्रापि महत् शब्दः विद्यते, अत्रापि महत् शब्दः सार्थकः एव। तर्हि अत्रापि आत्वं महादेवः महाविष्णुः इतिवत् महद्भूतः इत्यत्रापि महद्भूतश्चन्द्रमाः इति प्रयोगः। तत्रापि महाभूतः इति किल इति वक्तव्यं वा? वस्तुतः असाधुः, एवं प्रयोगः नास्ति। अतः महद्भूतः इति वक्तव्यं वा इति पृच्छति। इत्युक्ते प्रष्टुः अयम् अभिप्रायः, महादेवः इत्यत्रापि महत् इति शब्दः सार्थकः, महद्भूतः इत्यत्रापि महत् इति शब्दः सार्थकः, उभावपि सार्थकौ। तर्हि उभयत्रापि आत्वं कुर्यात् किल। केन? अर्थग्रहणपरिभाषारीत्या पश्यामः, कर्तव्यं किल। परन्तु किमर्थं न क्रियते? तत् कर्तव्यं किल इति पृच्छति। परन्तु तत् तथा न कर्तव्यम् इति आत्मनिवृत्तये अन्या एका परिभाषा आरभ्यते।
ननु एवमपि महद्भूतश्चन्द्रमाः इत्यत्र आन्महतः इत्यात्व आपत्तिः अत आह गौणमुख्ययोः मुख्ये कार्यसम्प्रत्ययः। इदानीं वदति सत्यम् उभावपि शब्दौ सार्थकौ, परन्तु महादेवः इत्यत्र महत् शब्दः मुख्यः। इदानीं महद्भूतः इत्यत्र महत् शब्दः गौणः। कथं ज्ञातुं शक्नुमः? उभयत्र महत् महति इति आनुपूर्वी समाना एव किल इति पृष्टे, ननु तत्र तावत् शिवः वस्तुतः महान् इति कारणात् तत्र वास्तविकमहत्त्वपर महत् शब्दः मुख्यः, मुख्यार्थपरः शब्दः मुख्यः, गौणार्थपरः शब्दः गौणः। इदानीं चन्द्रमाः वस्तुतः महान् न, अतीव स्वल्पः अस्ति सः शिवस्य शिरसि, तृतीया चन्द्रः इति नमस्क्रियते पूज्यते, अतीव स्वल्पः सः, रेखा एव चन्द्रलेखा इत्येव किल उच्यते। तर्हि कथं वा तत्र महच्छब्दः आरोप्यते इत्युक्ते महत्त्वम् आरोप्यते, महत्त्वरूप अर्थः आरोप्यते इति कारणात् तत्र विद्यमानमहत् शब्दः गौणः। तत्र सूत्रे आन्महतः इति महत् शब्दः निर्दिष्टः, स च मुख्यार्थविशिष्टः महत् शब्दः ग्राह्यः। महत् शब्दस्य अर्थत्वेन वाच्यत्वेन मुख्यार्थविशिष्टः महत् शब्दः ग्राह्यः। एवं च किं भवति? महादेवः महाविष्णुः इत्यादावेव किं भवति? आत्मं भवति। महद्भूतः इत्यत्र गौणार्थविशिष्टः गौणः शब्दः इति कृत्वा कार्यं न भवति। एवं च महद्भूतः इत्येव प्रयोगः। गौणमुख्ययोः मुख्ये कार्यसम्प्रत्ययः। गौणमुख्ययोः इत्युक्ते गौणशब्द मुख्यशब्दयोः मध्ये मुख्यशब्दे एव कार्यसम्प्रत्ययः, कार्यज्ञानं भवति इत्युक्ते कार्यं कर्तव्यम् इति अर्थः। तत्र गौणः नाम कः? गौणशब्दस्य इदानीम् अर्थः मुख्यशब्दस्यापि अर्थः क्रियते। गुणात् आगतः गौणः। तत्र गुणः नाम अप्रधानः इति वयं वदामः। गुणः नाम अप्रधानः। अत्र गौणः नाम गुणात् आगतः। गुणात् इत्युक्ते गुणात् हेतोः आगतः इत्यर्थः। अयम् अभिप्रायः। इदानीम् एकः शब्दः विद्यते। इदानीं गौः इति शब्दः, गौः इति शब्दस्य लोकप्रसिद्धः वास्तविकः अर्थः कः इत्युक्ते चतुष्पात् पशुरेव मुख्यः, स एव प्रसिद्धः इति कारणात् स एव मुख्यः। इदानीं तावत् पशौ के गुणाः सन्ति इति पृष्टे जाड्यम् अस्ति, मान्द्यम् अस्ति, एतादृशगुणाः सन्ति। एते गुणाः स्वभावाः, पशुनिष्ठधर्माः स्वभावाः। एते एव गुणाः न, अपि तु एतत् सदृशगुणाः मनुष्ये एकस्मिन् विद्यते। एकश्चन मनुष्यः विद्यते, तत्रापि तस्मिन्नपि मनुष्ये जाड्यं विद्यते, मान्द्यं विद्यते। तत् जाड्यं पशुजाड्यसदृशं विद्यते, तत् मान्द्यं पशुमान्द्यसदृशं विद्यते। एवञ्च अयं किं करोति? पशौ, गोशब्दवाच्ये पशौ ये गुणाः सन्ति ते सर्वेपि गुणाः अस्मिन् मनुष्येपि सन्ति इति कृत्वा, गुणाः सन्ति इति कृत्वा गुणान् कारणत्वेन हेतुत्वेन आश्रित्य गुणात् इति हेतोः पञ्चमी, गुणात् हेतोः अयं किं करोति? प्रयोक्ता चतुष्पात् पशौ यः गोशब्दः विद्यते तं गोशब्दं तस्मिन् मनुष्ये अपि प्रयुङ्क्ते। मनुष्यं दृष्ट्वा अयमपि गौः इति वदति, गौः बाहीकः इति वदति। तर्हि अयं शब्दः केन हेतुना मनुष्ये प्रवृत्तः इत्युक्ते गुणात्। गुणात् इत्युक्ते ये धर्माः सन्ति ते कारणीभूताः हेतुभूताः। गुणात् हेतोः आगतः गौणः। एवञ्च मनुष्यपरः गोशब्दः गौणः इत्युच्यते। एवञ्च शब्दः कथं वा गौणः भवति? शब्दः समानः एव किल। पशुपरः अपि गोशब्दः गो इत्येव विद्यते, मनुष्यपरोपि गोशब्दः गो इत्येव विद्यते। तर्हि कथं वा तत्र भेदः इत्युक्ते गुणान् आदाय अन्यत्र प्रवृत्तः अयं शब्दः स्ववास्तविकसङ्केतित अर्थं त्यक्त्वा इति। यथा गोशब्दस्य जाड्यादिगुणनिमित्तः अर्थः बाहीकः। गोशब्दस्य कः अर्थः? बाहीकः अर्थः। बाहीकः नाम शिष्टेभ्यः बहिर्भूतः इत्यर्थः। एवं रीत्या समापयामः अनया।